सर्वेषां स्वागतं। वयं श्रीमद् रामायणे षोडश सर्गः। गत सर्गे रावणवधा निमित्तम् उपायः इति विषये किञ्चित् दृष्टवन्तः। अस्मिन् तत्र उपायस्य कृते के आगच्छन्तु इत्यादिकं। प्रथमं पायसस्य आगमनमपि वयं पश्यामः। अग्रे वृक्षः इत्युक्ते तत्र वयं बकः इति प्रायः वक्तुं शक्यते, एलुगुबण्टि इति वदन्ति। तथा इत्युक्ते कः जाम्बवान्, तस्य वानराणाम् उत्पत्तिः इत्यादिकं वयं प्रायः एतत् सर्गद्वये भवति। एकं सर्गमध्ये परिशीलयामः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। षोडशः सर्गः। ततो नारायणो देवो वियुक्तः सुरसत्तमैः जानन्नपि सुरानेवं श्लक्ष्णं वचनमब्रवीत्। उपायः को वधे तस्य रावणस्य दुरात्मनः यमहं तं समास्थाय निहन्यामि ऋषिकण्टकम्। अत्र इतोपि स्पष्टं किञ्चित् कथा पृष्ठतः गता इति भवति। इत्युक्ते नारायणः देवान् पृष्टवान्, विष्णुः अस्तु देव गन्धर्व सिद्ध यक्ष राक्षसानां हस्ते वधा मास्तु मम, तत्र अहम् अवध्यः भवेयम् इति सः पृष्टवान्। तर्हि इतोपि सन्ति किल, वानराः सन्ति, तत्र एवं वृक्षाणः सन्ति, अपि च मानवाः सन्ति। कस्मिन् रूपे अहम् आगमिष्यामि इति श्रीविष्णुः एव देवतान् पृष्टवान् इति अत्र प्रसङ्गः अस्ति। कथम् अहम् आगच्छामि इति। तर्हि एवमुक्ता सुराः सर्वे प्रत्यूचुः विष्णुमव्ययम् मानुषीं तं तनुम् आस्थाय रावणं जहि संयुगे सहिते पे तपस्तीव्रं दीर्घकालं वरिन्दम येन तुष्टो अभवत् ब्रह्म लोकपूर्वजः सन्तुष्टः प्रददौ तस्यै राक्षसाय वरं प्रभुः नानाविधेभ्यो भूतेभ्यो भयं नान्यत्र मानुषात्। पुनः विष्णुना सह एवमेव वार्तालापः भवति। पूर्वं सः एवं यज्ञं कृतवान्, सः तपः कृतवान्, सन्तुष्टः ब्रह्म एवं वरं दत्तवान्, अतः भवान् मानुषरूपेण आगच्छतु कृपया इति देवताः सर्वे तं पृच्छन्ति। अवज्ञाताः पुरातेन वरदाने हि मानवाः एवं पितामहः तस्मात् वरं प्राप्य सदर्पितः। पितामहः इत्युक्ते तत्र सर्वमपि ब्रह्मदेवः इति। उत्सादेति लोकान् स्त्रीन् स्त्रियांश्चापि अपकर्षति तस्मात् तस्य वधो दृष्टो मानुषेभ्यः परन्तपः। मनुष्यान् सर्वान् सः पीडयन् अस्ति, अतः तस्य यदि वधा भवति तर्हि मनुष्याः सन्तुष्टिम् अनुभवन्ति, अतः भवान् मनुष्यरूपेण आगच्छतु इत्येतद् वचनं श्रुत्वा सुराणां विष्णुरात्मवान् पितरं रोचयामास तथा दशरथं नृपम्। यथा पितापि पुत्रः यदि भवति तर्हि पितुः अपि आनन्दः भवति, अतः अस्तु इति एषः विष्णुः अपि अङ्गीकृतवान् इति। न चापि अत्र पुत्रो नृपतिः तस्मिन् काले स चापि अपुत्रो नृपतिः तस्मिन् काले महाद्युतिः अयजत् पुत्र्यामिष्टिं पुत्रेप्सुः अरिसूदनः। शत्रु तत्र सूदनाय इत्युक्ते हननाय सः तत्र आगन्तव्यः अस्ति, अतः दशरथः अत्यन्तं तत्र उत्तमः उन्नतः गुणी अस्ति, अतः तस्य आनन्दाय अहं जन्म प्राप्नोमि इति। ततो वै यजमानस्य
पावकादतुल प्रभं प्रादुर्भूतं महद्भूतं महावीर्यं महाबलं कृष्णरक्तांबरधरं रक्तास्यं दुन्दुभिस्वरं स्निग्ध हरिवृक्ष तनुजः श्मश्रु प्रवणमूर्धजं यज्ञपुरुषस्य वर्णनं प्रचलति। सः तत्र वस्त्रं कीदृशं धृतवान्, आभरणानि धृतवान्, यः आगत्य पायसं दत्तवान् तस्य शुभलक्षणसम्पन्नं दिव्याभरणभूषितं शैलशृङ्गसमुत्सेतं तृप्तशार्दूलविक्रमं दिवाकरसमाकारं दीप्तानलशिखोपमं तप्तजाम्बूनदमयं राजतां ततः परिच्छदां दिव्यपायस संपूर्णां पात्रीं पत्नीमिव प्रियां प्रगृह्य विपुलां दोर्भ्यां स्वयं समायाय इयम् इवा इत्युक्ते एतत् सर्वमपि स्वयं पत्नीभ्यः ददातु इति एकः दिव्यपुरुषः अग्नेः बहिः आगतवान्। समवेक्ष्य ब्रवीद्वाक्यम् इदं दशरथं नृपं प्रजापत्यं नरं विद्धि मामेहाभ्यागतं नृप अहं साक्षात् प्रजापतिः इत्युक्ते तत्र ब्रह्मदेवेन आज्ञापितः अहम् अत्र आगतवान् अस्मि। ततः परं तदा राजा प्रत्युवाच कृताञ्जलिः भगवन् स्वागतं ते अस्तु किमहं करवाणि ते अधो पुनरिदं वाक्यं प्रजापत्यो नरो ब्रवीत् राजन्नश्चयन् देवा सद्य प्राप्तमिदं त्वया इदं तु नृपशार्दूला पायसं देवनिर्मितं प्रजाकरं गृहाण त्वं धन्यम् आरोग्यवर्धनम्। एतत् अस्माकं मनसि भवेत्। वयं वस्तुतः एतावत्पर्यन्तं मम कथनम् अपि चलनचित्रस्य प्रभावेण अस्ति, किन्तु अत्र रामायणे रचितमस्ति। किमिति इत्युक्ते कश्चन दिव्यपुरुषः एवम् आभरणैः धृतः तत्र काषायादिकं वस्त्राणि धृत्वा रक्त तत्र वर्णवस्त्राणि धृत्वा तत्र सभाप्राङ्गणम् आगतवान्। बहिः तं दृष्ट्वा दशरथः स्वागतम् इति कृत्वा उपवेश्य अहं किं कर्तुं शक्नोमि स्वागतम् इति दशरथः पृष्टवान् इति। इत्युक्ते अस्माभिः अत्र यज्ञः समाप्तः अस्ति, अतः यज्ञस्य फलं दातुं यज्ञपुरुषः एव ततः आगतवान्, अग्नितः न आगतवान्। ओके, यः आगतवान् सः यज्ञपुरुषः, अतः प्राजापत्यः साक्षात् ब्रह्मा एव इति सः वदति। आगत्य एतत् पायसं ददातु इति सः वदति। भार्याणाम् अनुरूपाणां नश्नीतेति प्रेच्छ वै तासु त्वं प्राप्स्यसे पुत्रान् यदद्धं यजसे नृप। यन्निमित्तं भवान् यज्ञं कृतवान् तत् पूर्णं भविष्यति, अतः कृपया भवान् एतत् पायसं स्वपत्नीभ्यः ददातु, ताभ्यः भवान् पुत्रान् प्राप्नोति, पुत्राः तत्र प्राप्स्यन्ति इति। ओके, तत्र पुत्रान् भवान् प्राप्स्यति इति। ओके, स्थेति नृपतिः प्रीतः शिरसा प्रतिगृह्यतां पात्रीं देवान्न सम्पूर्णां देवदत्तां हिरण्मयीं। तत्र सुवर्णमय पात्रम् अस्ति, पात्रे पायसम् अस्ति, तत् पात्रम् एतस्मै दत्तवान्। अभिवाद्य च तद्भूतम् अद्भुतं प्रियदर्शनं मुदा परमया युक्तः चकार अभिप्रदक्षिणम्। तत्पात्रं स्वीकृत्य यः आगतवान् तस्य प्रदक्षिणमपि कृत्वा अत्यन्त विनयेन तत् पायसपात्रं स्वीकृतवान्। तस्य दशरथः प्राप्य पायसं देवनिर्मितं बभूव परमप्रीतः प्राप्य वित्तमिवाधनः। सः अत्यन्त प्रीतः, देवनिर्मित पायसं तत्, एतत् अस्माभिः ज्ञातव्यम्। देवनिर्मित पायसं ततस्तदद्भुत प्रख्यं भूतं परमभास्वरं संवर्तयित्वा तत्कर्म तत्रैवान्तरधीयत हर्षरश्मिभिः उद्योतं तस्यान्तःपुरं
बभौ शारदास्य अभिरामस्य चन्द्रस्यैव नभोंशुभिः सह अन्तःपुरं प्रविश्यैव सर्वमपि सर्वे तत्र सन्तुष्टाः सन्ति सभायां विद्यमानाः सर्वे अपि तत्र यदा दिव्यपुरुषः आगत्य पायसं दत्तवान् तत् स्वीकृत्य एषः पत्नीनां प्रकोष्ठान् एकैकस्य समीपं गत्वा पायसं दत्तवान्। इदानीम् अत्र पायसं कथं विभागं कृत्वा दत्तवान् इति वयं किञ्चित् अत्र श्लोकेषु अवगम्यते। प्रविश्यैव सः अन्तःपुरं प्रविश्यैव कौसल्याम् इदम् अब्रवीत् पायसं प्रतिगृह्णीष्व पुत्रीयं त्वदिदमात्मनः भवती पुत्रवती भवितुं शक्नोति भवती एतत् पायसं स्वीकरोतु। कौसल्यायै नरपतिः पायस अर्धं ददौ तदा अर्धं कृतवान् पायसम् अर्थं कृत्वा अर्थं तस्यै दत्तवान्। लब्धादर्थं ददौ चापि सुमित्रायै नराधिपः यद् अर्थमस्ति तत्र अर्थभागं सुमित्रायै दत्तवान्। कैकेय्यै च अवशिष्टार्थं ददौ पुत्रार्थकारणात् तत्र प्रायः पादभागः अस्ति खलु तत्र तत् पुनः अर्थं कृतवान्। अर्थं कृत्वा कैकेय्यै कृते दत्तवान्। प्रददौ च अवशिष्टार्थं पायसामृतोपम् अनुचिन्त्य सुमित्रायै पुनरेव महीपतिः। तर्हि पुनः इतोपि स्वल्पः भागः अवशिष्टः अस्ति खलु चतुर्थभागः तत् पुनः सुमित्रायै दत्तवान्। एवं तासां ददौ राजा भार्याणां पायसं पृथक् तास्वेतत् पायसं प्राप्य नरेन्द्रस्य उत्तमा स्त्रियः सम्मानं मेनिरे सर्वाः प्रहर्षोदितचेतसः ततस्तुता प्रास्य तदुत्तमस्त्रियो महीपतेरुत्तमः पायसं पृथक् हुतासनादित्य समान तेजः क्षीरेण गर्भान् प्रतिपेतरेतदे। यदा पायसं स्वीकृतवन्तः तदा किञ्चित् स्वल्पकाले एव ताः पत्न्यः सर्वाः अपि गर्भवत्यः अभवन्। ततस्तु राजा प्रसमीक्ष्य ताः स्त्रियः प्ररूढगर्भाः प्रतिलब्धमानसाः बभूव हृष्टिस्त्रिदिवे यथा हरिः सुरेन्द्रसिद्धर्षिगणाभिपूजितः। तत्र सर्वेपि आनन्दम् अनुभूतवन्तः गर्भवत्यः अभवन् इति अत्र षोडशे सर्गे कथा अस्ति। अत्र अन्तरार्थः कः इत्युक्ते वयं वस्तुतः गत सर्गे वयं दृष्टवन्तः यज्ञं करोति यज्ञात् यज्ञपुरुषः आगच्छति इत्यादिकम् इत्युक्ते अत्र यज्ञः केन करणीयं मानवेन करणीयम् एव इति। यज्ञः इत्युक्ते किम् इत्युक्ते मनसि तत्र चिन्तनम् अग्निः वयं पूर्वं पठितवन्तः सत्त्व रजः तमोः गुणाः इति तत्र अतः तत् यज्ञं कः करोति मानवः एव करोति खलु। यज्ञनिर्वहणं कः करोति मानवः एव कर्तुं शक्नोति। अतः रावणस्य वधं कः करोति मानवः एव कर्तुं शक्नोति। अतः महाभगवान् मानवः इव आगतवान् अस्ति। अत्र एतदेव वयं पूर्वमपि किञ्चित् तत्र सीता इत्युक्ते वस्तुतः रामस्य व्यक्तिः इति तदपि वयं स्वल्परूपेण पठितवन्तः। यथा सीता रामयोः तत्र जीवनमस्ति तथा अस्माकं भगवतः मध्ये जीवनं भवेत्। एतत् आत्मा तत् परमात्मा इति अत्र यदा एते सर्वे उक्तवन्तः तदा सः अस्तु मानवः एव आगच्छामि इति सः उक्तवान् इति निर्दिष्टमस्ति। तदेव पुनरुक्तिः अभवत्। यज्ञपुरुषस्य आगमनमस्ति। साक्षात् विष्णुः एव 4 रूपान् अपि धृतवान् इत्यपि अत्र अभवत्। वस्तुतः राम लक्ष्मण भरत शत्रुघ्नौ अपि धर्म अर्थ काम मोक्षः इत्यपि वदन्ति। रामः तत्र धर्मः इति अन्ये त्रयः अपि अर्थ काम मोक्षः। यथा अर्थ काम मोक्षः
धर्मबद्धं भवेत्। अतः अन्ये त्रयः सोदराः अपि रामम् अनुसृत्य एव ते सर्वदा सम्पूर्ण रामायणे तथा एव कुर्वन्ति। अतः वयं तत्र सृष्टेः उत्पत्तिः अपि वयं पठितवन्तः। एतदेव रामावतारे तत्र सृष्टिः अभवत् इत्युक्ते तत् रामायणे सृष्टिरहस्यमपि अस्ति, उपनिषदि वेदे च यदुक्तं तदपि अस्ति इति कारणात् रामायणस्य पठनेन वयं तत् उपनिषत् वेदानां सारांशमपि अवगच्छामः इति अपि अत्र वदन्ति। एतदेव पायसस्य वयं पूर्वम् उक्तौ पठितवन्तः। अग्निः, अनन्तरं तत्र जलम्, अनन्तरं पृथिवी इति। तेजः इत्युक्ते अग्निः इति। अतः तस्य जन्म एव अत्र विशेषरूपेण उक्तम्। अतः एतत् सर्वं स्पष्टं वयम् अवगच्छामः। यज्ञम् इत्युक्ते अन्यत् किमपि नास्ति, अस्माकम् अन्तः मथनम् एव, चिन्तनमथनं। सात्विकगुण अभिवृद्धिः करणीयम्। यदि सत्त्वगुणम् अस्ति चेदेव वयं पुरुषोत्तमं प्राप्तुं शक्नुमः। स्वस्ति।